अनन्तावतारस्तोत्रम्। श्रीगणेशाय नमः। आङ्गिरस् उवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्म प्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविनः संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरस् उवाच अनन्तावताराश्च
गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांस विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरनः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविनः संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरसुवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि
मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांस विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरणः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरसुवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च
देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरनः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरसुवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै
देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरणः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरसुवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो
ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरणः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाय नमः। आङ्गिरसुवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदरिति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रु वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः
सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकः गः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिर्वहर्णः आखुगः शक्तिब्रह्मासन तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनस्रचायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकः येषां भजन्मात्रेण स्वस्वब्रह्मप्रधारकः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिः दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपास्रचाष्टौ विघ्नहरणः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निर्वृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वसते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः इति मुद्गलपुराणान्तर्गतं गणेशावतारस्तोत्रं सम्पूर्णम्।